अथो श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां सप्तम स्कंदे प्रथमोऽध्यायः प्रारंभः। श्री राजोवाच समः प्रियः सुहृद् ब्रह्मन् भूतानां भगवान् स्वयं इन्द्रियस्वार्थकथं दैत्यान् अवदीत् विषमो यथा नहि अस्वार्थः सुरगणैः साक्षात् निःश्रेयसात्मनः नैवासुरेभ्यो विद्वेषो नोद्वेगश्चागुणसो हि इति न सुमहाभागो नारायणो गुणान् प्रति संशयो सुमहान् यातस्तद्भवांश्चेत्तुमर्हसि। श्रीशिवाचो साधुपृष्ठं महाराजो हरिश्चरितमद्भुतम् यद्भागवतो महात्म्यं भगवद्भक्तिवर्धनं गीयते परमं पुण्यं ऋषिभिर्नारदादिभिः न्यत्या कृष्णाय मुनये कथयिष्ये हरिः कथां निर्गुणो योऽपि हि अजो अव्यक्तो भगवान् प्रकृतिः परः स मायागुणमाविश्य बाध्यबाधकतां गतः सत्यं रज रजस्तम इति प्रकृतेरनात्मनो गुणः न तेषां जुग्पत् राजन् हास उल्लास एव वा जयो काले तु सत्यस्य देवर्षीण रजो असुराणो तमसो रक्षो जक्ष रक्षांसि तत्कालानुगुण अवयत् ज्योतिरादिरिवा भाति संघ्यातात् न विविच्यते विद्वन्त्वात्मनोमात्मस्थं मथित्वा कवयो अन्ततः यदा शिशिक्षु पुर आत्मनः परो रजः सृजत्येष पृथक् मायया सत्यं विचित्रासु ऋणंसु ईश्वरः स्वैष्यमानस्तम इरयति असौ कालं चरन्तं सृजति ईशो आश्रयं प्रधानपुंभ्यां नरदेव सत्तकृत् कालं चरन्तं सृजति ईशो आश्रयं प्रधानपुंभ्यां नरदेव सत्तकृत् य एष राजन् ओपि कालो ईशिता सत्यं सुरानेकोमेवो सुरानेकोमेवैधयति अतः ज एषो राजन् य एष राजन् ओपि कालो ईशिता सत्यं सुरानेकोमेवैधयति अतः तत्प्रत्यनीकानुसुरानो तत्प्रत्यनीकानुसुरानो सुरप्रिय रजस्तमस्कानो प्रमीणति गुरुश्रवः अत्रैव उदाहृतः पूर्वमितिहासः सुरर्षिना अत्रैव उदाहृतः पूर्वम् इतिहासः सुरर्षिना प्रीत्वा महाक्रतौ राजन् पृच्छते अजातशत्रवे दृष्ट्वा महद्भुतं राजन् राजसूये महाक्रतौ वासुदेव भगवती साजुज्यं चोदी चेदीभूयः दृष्ट्वा महद्भुतं राजन् राजसूये महाक्रतौ वासुदेव भगवती साजुज्यं चेदीभूयः तत्रासीनं सुरर्षिं राजा पण्डुसुतक्रतौ प्रपच्छ विस्मितमना मुनीनां शृण्वतामिदं। श्रीयुधिष्ठिरुवाच अहो अत्वद्भुतं हि एतद्दुर्लभैकान्तीनाम् इव वासुदेवे परे सत्त्वे प्राप्तिश्चैद्यस्य विद्दिशः एतद्विदितुमिच्छामः सर्व एव मुनयः वयं मुनेः एतद्विदितुमिच्छामः सर्व एव वयं मुने भगवन्निन्दयाव्येनो दीयैस्तमसी पातितः दमो घोषसुतः पापम् आरभ्यो कलो भाषणात् सम्प्रति अमर्षि गोविन्दे दन्तवर्कश्च दुर्मतिः
सपतो रसकृद् विष्णुं सपतो रसकृद् विष्णुं यद् ब्रह्म परम वयम् शित्रो न यातो जिह्वायं नान्ध्यं बिभीषतुस्तमः कथं तस्मिन् भगवति दुरवग्राह्यो धामनि पश्यतां सर्वलोकानां लयितो लयमितु मञ्जसा एतद् ब्रह्मति मे बुद्धिर्दीपार्जिदीव वायुना ब्रूहि एतद् अद्भुततमं ब्रूहि एतद् अद्भुततमं भगवान हि अत्रो कारणं श्रीभद्रायणी उवाच राज्ञस्तद्वचो आकर्णो नारदो भगवान ऋषिः तुष्टः प्राहो तमाभाष्यो शृण्यतास्तत्सदः कथा श्रीभद्रायणी उवाच राज्ञस्तद्वचो आकर्णो नारदो भगवान ऋषिः तुष्टः प्राहो तमाभाष्यो शृण्यतास्तत्सदः कथा सिनादवाजो निंदन स्तवो सत्काराणी सत्कारण्यक्यार्थम कलेवरम निंदन स्तवो सत्कारण्यक्यार्थम कलेवरम सिनादवाजो निंदन स्तवो सत्कारण्यक्यार्थम कलेवरम प्रधान परयो राजन न बीपे अविवेकेन कल्पितं हिंसा तदभिमानेन दंडोपारुष पारुषयोर्यथा वैषम्यमिहो भूतानां ममाहुमिति पार्थिव जन्नो जन निबद्धो अभिमानो अयम् जन निबद्धो अभिमानो अयम् तद्वधात् प्राणिनां वधः तथा न यस्सो कैवल्याद् अभिमानो अखिलात्मनः परशो दमकर्तुर्हि हिंसा केनासो कल्पते तस्माद् बहिरानुबन्धेन निर्वैरेण भयेन वा स्नेहात् कामेन वा युञ्ज्यात् कथञ्चिद् निक्षते पृथक् यथा वैरानुबन्धेन मर्तस्तन्मयताम् इयात् न तथा भक्तियोगेन इति मे निश्चिता मतिः कीटः प्रसस्कृता रुद्धो कुड्डयां तमनुस्मरन् संग्रम्भो भयजोगेन विन्दते तत्स्वरूपतम् एवं कृष्णे भगवती माया मनुज ईश्वरी वैरेण पुतो पाप्नानः स्तम् आपूरनुचिन्तया कामाद् देशाद् भयात् स्नेहाद् यथा भक्तेश्वरे मनः आवेशो तदघं हित्वा बहवस्तद्गतिं गतः गोपोः कामाद् भयाद् कंसो देशात् चैद्दाद्दयो नृपः सम्बन्धात् सम्बन्धात् वृषयो स्नेहाद् जुयं भक्त्या वयं विभो कतमो योपीन वेनः स्वात् पञ्चानं पुरुषं पति तस्मात् केनापि उपायेन केनापूपायेन मनः कृष्णे निवेशयेत् तस्माद् केनापि उपायेन मनः कृष्णे निवेशयेत् मातृश्रेयो वश्चैद्यो दन्तो वक्रश्च पाण्डव पार्षदप्रभटौ विष्णुर् विप्रशापात् पदच्युतौ श्रीयुधिष्ठिरवाच कीदृशः कशो वशापो हरिदासाभिमर्षणः अश्रद्धेयो इवाभाति हरेरेकान्तीनां भवः देहे इन्द्रियासु हीनानां वैकुण्ठपूर्ववासिनां देहो सम्बन्धमेतद् आख्यातुमर्हसि देहि देहे इन्द्रियासु हीनानां वैकुण्ठपूर्ववासिनां देहो सम्बन्धमेतद् आख्यातुमर्हसि सिनर्दवाच एकदा ब्रह्मणः पुत्रा विष्णुर्लोकं यदृच्छया सनन्दादयो युग्मश्चरन्तो भुवनत्रयम् पंचो षड़ो पंचो षड़ाया
पंचोषडायो नारभा पंचोषडायो नारभा पूर्वेषाम् ओपि पूर्वजः पंचोषडायो नारभा पूर्वेषाम् ओपि पूर्वजः दिग्वाससः शिशूनो मत्वा दास्तौतानो प्रत्यषेधताम् अशपन् कुपिता एवं जूवं वासं नोचारहत रजस्तमोभ्यां रोहिते पादमूले मदुद्दिशः पापिष्ठां आसुरीं जोनिं बालिशौ जातोमाशत एवं सप्तौ सभवनाद् पतन्तौ तौ कृपालुभिः प्राप्तौ पुनर्जन्मोभिर्वहं त्रिभिर्लोकायुकल्पताम् यज्ञते तौ दीते पुत्रौ दैत्यो दानववन्दितौ हिरण्यकशिपुर्ज्येष्ठो हिरण्याख्यो अनुजस्ततः हतो हिरण्यकशिपुर्हरिणा सिंहरूपिणा हिरण्याख्यो धरोद्धारे बिभ्रता सौकरं वपुः हिरण्यकशिपुः पुत्रं प्रह्लादं केशवप्रियं जिघांसुरकरोत् नाना यातना मृत्युहेतवे त्वं सर्वभूतात्मभूतं प्रशान्तं समदर्शनं भगवत्तेजसा स्पृष्टं नाशकनाद् हन्तुमुद्यमै ततस्तौ राक्षसौ जातौ केशिन्यां विश्रावसुतौ रावणः कुम्भकर्णश्च सर्वलोकोपोतापनौ तत्रापि राघवो भूत्वा नहनच्छापमुक्तये रामवीर्यं श्रोषसि त्वं मार्कण्डेयो मुखात् प्रभो तावत्र तौ अत्र क्षत्रियौ जातौ मातृसस्रात्मजौ तव अधुना शापो निर्मुक्तौ कृष्णचक्रो हत अंहसौ वैरेणानुबन्धो तीव्रेण धनेन अच्युतात्मतां नीतौ पुनर्हरेः पार्श्वं जगमतुर्विष्णुपार्षदौ श्रीयुधिष्ठिरुवाच विद्वेषो दैते पुत्रे कथम् आसीत् महात्मनि भूहि मे भगवन् जेन प्रह्लादस्वाच्युतात्मता इति श्रीमद्भागवत महाप्रभुसंहितायां वैयासख्यां सप्तम स्कन्धे युधिष्ठिर नारद संवादे प्रथमोऽध्यायः समाप्तः अथो श्रीमद्भागवत महाप्रभुसंहितायां वैयासख्यां सप्तम स्कन्धे द्वितीय अध्यायः प्रारम्भः श्रीनारदुवाच भातरी एवं विनिहते हरिना क्रूरमूर्तिना हिरण्यकशिपुराजन् पर्यतपत् रुषा शुचा आहो चेदं रुषापूर्णः सन्दष्टदशनच्छदः कोपोज्ज्वलद्भां चक्षुभ्यां निरीक्षन् धूम्रमम्बरम् करालदंष्ट्रोग्रदृष्टा दुष्प्रेक्ष्य भ्रुकुटिमुखः शूलमुद्यम सदसि दानवान् इदम् अबुवृत् भो भो दानवो दैत्यया दिमुर्दस्त्रार्खो संभरो शतोबाहो हयग्रीव नमुचे पाकु इल्वल विप्रचीते मम वचः कुलो मनो शकुनादयो शृणुतान्तरं सर्वे क्रियताम् आशु मा चिरम् सपत्नैर्घातितः क्षुद्रैर्भ्राता मे दयितः सुहृत् प्राश्नि ग्राहेण हरिणा समेनोऽपि उपधावनै तस्यो त्यक्तः स्वभावस्यो घृणेर्मया बनूकसः भयन्तं भजमानस्य बालसेवास्थिरात्मनः मच्छूलो भिन्नो ग्रीवस्य भूरिना रुधिरेण वै अश्रिक्प्रियं तर्पयिष्ये भातरं मे गतो व्यतः तस्मिन् कूटे हिते नष्टे कतो मूले वनस्पतौ विटपा इव शुष्यन्ति विष्णुप्राणा इवौकसः तावद् जातो भुवं जूयं ब्रह्मखत्रो समेधिताम्
सुदयध्यम सुदयध्यम तपोयज्ञो साध्यायो व्रतोदानिनः विष्णुर्द्विजक्रियामूलो यज्ञो धर्ममयं पुमा मयः पुमान् देवर्षि पितृभूतानां धर्मस्य च परायणं यत्र यत्र द्विजागावो वेदा वर्णाश्रम क्रियः तत् त्वं त्वं जनपदं यातु सन्दीपयतो वृश्चत इति ते भर्तिर्निर्देशमादायो शिरसाद्रितः तथा प्रजानं कदनं विदधु कदनप्रियं पुरोग्रामो भजज्ञान क्षेत्रारामाश्रमाकराण खेटो खर्वटो भूषांश्च ददहु पत्तनानि च केचित् खनित्रैर्विविदु सेतु प्रकार गोपुराण आजीव्यांश्चिच्छिदूर्दु वृक्षान् केचित् परशुपानयः प्रादहं शरण्यानेके प्रादहं शरण्यान्येके प्रजानां ज्वलित उल्मुकै एवं विप्रकृते लोके दैत्येन्द्रानुचरैर्मुः दिवं दिवः परित्याज्यो भुवि चेरुरलक्षिता अलक्षिता हिरण्यकशिपुर्भाद हिरण्यकशिपुर्भ्रातुः सम्पदे तस्यो दुःखितः कृत्वा कटु उदकादिनि भातृप्रत्यान् असन्तयत् शकुनीं संबरं वृष्टिं भूतो संत्यापनं भृकं कालनाभं महानाभं हरिसुष्मुमथोत्कचं तन्मातरं सृष्णां भानुं दितिञ्च जननीं गिरा श्रख्नया देशकालज्ञ इदम् आहो जनेश्वर हे हिरण्यकशिपुर्वाच अम्ब्याम्बो ते वधूः पुत्रा वीरो मार्हतो शोचितुं रिपोरभिमुखे श्लाघ्यो सुरानं वद ईप्सिता हिरण्यकशिपुः उवाच अम्ब्याम्बो हे वधूः पुत्रा वीरो मार्हतो शोचितुं मार्हतो शोचितुं अम्बाम्ब हे वधूः पुत्रा वीरो मार्हतो शोचितुं रिपोरभिमुखे श्लाघ्यो सुरानं वदो ईप्सितः भूतानं इहो संवासः प्रोपायामि वो सुव्रते दैवे नैकत्रो नीतानां उन्नीतानां सकरमभि नित्यो आत्मा अव्ययो शुद्धः सर्वगोः सर्ववित्परः धत्ते असौ आत्मनो लिंगं मायया विसृजन गुणान् नित्यो आत्मा वयो शुद्धः सर्वगोः सर्ववित्परः धत्ते असौ आत्मनो लिंगं मायया विसृजन गुणान् यथाम्बसा प्रचलता तरवो योऽपि चलायिव चक्षुषा ब्रह्ममानानेन ब्रह्ममानेन दृश्यते चलति बभू यथाम्बसा प्रचलता तरवयोऽपि चलायिव चक्षुषा ब्रह्ममानेन दृश्यते चलति बभू एवं गुणैर्ब्रह्ममाने मनसि अविकलः अपमान याति मत्सम्मतां भद्रे हि अलिङ्गो लिङ्गवानिव एषोऽत्म विपर्यासो हि अलिङ्गे लिङ्गभावना एषो प्रिया प्रियैर्जोग वियोगः कर्म संसृतिः सम्भवश्च विनाशश्च शोकश्च विविधः श्रितः अविवेकश्च चिन्ता च विवेकाश्रितिरेव च अत्रापि उदाहरन्तिमिमम् इतिहासं पुरातनम् अत्रापि उदाहरन्तिमिमम् इतिहासं पुरातनम् जमस्व प्रेतबन्धूनां संवादं त्वं निबोधत उशीनरेषु अभुद्राया सुयज्ञो इति विश्रुतः स्वपत्नैर्निहतो युद्धे ज्ञातयोस्तम् उपासत विशीर्णरत्नकवचं बिभ्रष्टाभरणश्रयं सरो निर्भिन्नहृदयं शयनाम् अश्रीगाविलं प्रकीर्णकेशं धस्ताक्षं रभसा दष्टदच्छदं रजः
कुंठो मुखाम्बोजम छिन्नायुधो भुजामृधे उशी नरेन्द्रम विधिना तथाकृतम पतिम महिष्यः प्रशमिक्षः दुक्षितः हतः स्म नाथेति करैरुह भृशं घ्रान्तो मुहुस्तत्पादयोरुपपातन रुदत्तो उच्चैर्दयिताङ्घ्रिपङ्कजं सिञ्चन्तो आश्रयि कुचकुङ्को मारुनै विश्वस्तः केशाभरणः सूचं नीणां सृजन्त आक्रन्दननाय आक्रन्दनया विलेपिरे अहो विधात्रा अकोरुणेन न प्रभो भवान प्रणीतो दिग्गोचरानां दृशाम् अहो विधात्रा अकोरुणेन न प्रभो भवान प्रणीतो दिग्गोचरानां दृशाम् उशीनराणाम् उशी वृत्तिदः पुरा कृतो धूना येन सुचां विवदन तया कृतज्ञेन वयं महीपते कथं वीणा स्वं सुहृत्त्वमेन ते जत्रानुजानं तवो वीरपादयो शुश्रूषोतीनां दिशो यत्रो यशसि एवं विलोपतीनां वै परिगृह्यो मृतं पतिम् अनिच्छोतीनां निर्हारम् अकोस्त्वं संज्ञावर्ततो एवं विलोपतीनां वै प्रगृह्यो मृतं पतिम् अनिच्छतीनां निर्हारम् अकोस्त्वं संज्ञावर्ततो तत्रोहापेतो बन्धूनां आश्रुतो परिवेदितम् आहो तान बालको भूत्वा यमः स्वयं उपागतः सिजम् उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोह सिजम् उवाच अहो अमीषां वयसाधिकानां विपश्यतां लोकविधिं विमोह तत्रागतस्तत्रो गतं मनुष्यं स्वयं सधर्मयोऽपि सचन्ति अपार्थम् अहो वयं धन्यतमा जदत्र त्यक्तः पितृभ्यां न विचिन्तयामः अभक्षमाना अबला वृकादिभिः स रक्षिता रक्षति जो हि गर्भे ज इच्छा एष सृजोतीदम् अव्ययु ज एव रक्षति अवलम्पते च ज तस्यावलः किरणम् आहु ऋषितुश्चराचरं निग्रहो संग्रहे प्रभुः तस्यावलः किरणम् आहु ऋषितुश्चराचरं निग्रहो संग्रहे प्रभुः पथि च्यूतं तिष्ठति दिष्टरक्षितं गृहे स्थितं यद् विहातं विनश्वति जीवति अनाथयोपि जीवति अनाथयोपि तदीक्षित वने गृहे अभिगुप्त अस्य हतो न जीवति भूतानि स्त्वैस्त्वैर्निजो योनि कर्मभिर्भवन्ति काले न भवन्ति सर्वशः न तत्रो आत्मा प्रकृतौ अपि स्थितस्तस्या गुणैरन्यतम हि बद्धते इदं शरीरं पुरुषसमूहयं यथा पृथग् भौतिकमीयते गृहं यथौ दौकै पार्थिवो त्वयि असैर्जनः कालेन यातो विकृतो मिनस्वति इदं शरीरं पुरुषसमूहयं यथा पृथग् भौतिकं ईयते गृहं यथौ दोकै पार्थिवै त्वय्यसैर्जनः कालेन जातो विकृतो विनश्वति यथा अनलो दारुषु भिन्न यते तथा अनिलो देहो गतः पृथक् स्थितः यथा नभः सर्वगतं न सज्जते तथा पुमान् सर्वगुणाश्रयः परः सुयज्ञो ननु अयं
सुजोग्यो ननु अयम सेते मूढ़ा जम अनुशोचत या श्रोता जो अनुभक्ति हो स न दृश्येत कर्चित न श्रोता नानुभक्तायम मुख्योपि अत्रो महानशुः जस्तु इहेन्द्रियो वानात्मा स च अन्यः प्राणो देहयोः भूतेन्द्रिय मनोलिंगानो देहानो चावचान विभु भजति उत्सृजति हि अन्यस्तच्चापि सेनो तेजसा जावद लिंगान्वितो हि आत्मा तावत् कर्म निबंधनम् ततो विपर्ययो क्लेशो माया जोग अनुवर्तते वितथो अभिनिवेशो अयम् वितथो अभिनिवेशो अयम् यद् गुणेषु अर्थो दृग्वचः तथा मनोरथः स्वप्नः सर्वो मैन्द्रियकं मृषा अथो नित्यम् अनित्यं वा नेहो शोचन्ति तद्विदः न अन्यथा शक्यते कर्तुं स्वभावः शोचतामिति लुब्धको विपिने कश्चित् पक्षिणां निर्मितो अन्तकः वितत्तजालं विदधे तत्र तत्रो प्रलोभयन् कुलिंगो मिथुनं तत्रो निचरत् समदिश्वतो तयोः कुलिंगी सहसा लुब्धकेन प्रलाविता असज्जतो सीचतंत्रां महिषी कालयंत्रिता कुलिंगस्त्वां तथापन्नं निरीक्षो भ्रीशो दुःखितः स्नेहादकल्पः कृपणः कृपणां पर्जो देवयत् स्नेहादकल्पः कृपणः कृपणां पर्जदेवयत् अहो अकुरुणो देवः स्त्रिया अकुरुणया विभुः कृपणं मानुशोचन्ताद्दिनया किं करिष्यति कामं नयतु मां देवः किम् अर्धेन आत्मनो हिमे दिनेन जीविता दुःखं मनेन विधुरायुषा विधुरायुषा कथं तु अजातपक्षान् स्तन्मातृहीनान् बिभर्मि अहं मन्दभाग्यः प्रतीक्षन्ते नीडे मे मातरं प्रजाः एवं कुलिङ्गं विलपन्तमारात् प्रिया वियोगातूरम् अश्रुकण्ठं स एव त्वं शाकुनिकः शरेण बिव्याधकालो प्रहितो निलीनः एवं जुयमपश्यन्तु आत्मापायम् अबुद्धयो नैनं प्राप्सतो शोचन्तः पतिं शतो वर्षशतैरपि शिरण्यकशिपुवाचो बालो एवं प्रवदति सर्वे विस्मितचेतसः ज्ञातयो मेनिरे सर्वम् अनित्यम् अजथोत्थितं यमो एतद् उपाख्यायो तत्रैव अन्तर्धीयत ज्ञातयोरपि सुजज्ञस्य चक्रुर्यत्सम्परायिकम् अतः शोचतो मा जुयं परञ्चात्मनम् एव वा क आत्मा कः परो वात्रोषियः पारक एव वा स्वपरो स्वपराभिनिवेशेन स्वपराभिनिवेशेन विना अज्ञानेन देहिनां श्रीनारदवाचो इति दैत्यपतेर्वाक्यम् नारदवाचो इति दैत्यपतेर्वाक्यम् दीतिराकर्णो शुश्नुषा पुत्रशोकं खनात् त्यक्त्वा तत्ते चित्तम् अधारयत् इति श्रीमद्भागवत महाप्रभु प्रवंस संहितायां वैया शिक्षां सत्वमे स्कन्धे युधिष्ठिर नारद संवादि द्वितीय शोकापोनोदनम द्वितीयोऽध्यायः समाप्तः अथो श्रीमद्भागवत महाप्रभु प्रवंस संहितायां वैया शिक्षां सप्तमे स्कन्धे तृतीयोऽध्यायः प्रारम्भः श्री नारदवाच हिरण्यकशिपु राजन् अजेयम् अजरामरम् आत्मनम् अप्रतिद्वन्द्वमेको राजम् व्याधित्सत सतेऽपि मन्दरोद्रोण्यां
परम दारुणम ऊर्ध बाहूर्नभो दृष्टि पादांगुष्ठाश्रित अवनि जटादि जटादि धीति भीरेजे संवार्तक इवांशुभि जटादि धीति भीरेजे संवार्तक संवार्तको इवांशुभि तस्मिं तपःस्तप्यमाने देवास्तनानि भेजिरे तस्यो मूर्धः समुद्भूत सधूम अग्निस्तपोमयः तिर्याग ऊर्ध्वमधो लोकानो प्रापद विश्वगीरितः चक्षुभूर नदी उदनवतः सदीपाद्रिचचालभु निपेतुः सगृहस्तारा जजल जज्ज्वलुच जज्ज्वलुश्च दिशो दिश दिशो दश दिशो दश स्तेनो तप्त्यादिवं त्यक्त्या ब्रह्मलोकं जयुः सुरः धात्रे विज्ञापयामासुर्देवदेवो जगत्पते दैत्येन्द्रो तपसा तप्ता दिविस्तातुं न शक्नुमः तस्योचोपशमं भूमन् विदेहि यदि मन्नसे लोकान् यावन्नक्षति बलिहारस्तवाभिभु तस्यायं किलो संकल्पश्चरतु दुश्चरं तपः श्रियतां किं न विदितः तौ अथापि निवेदितं तस्यायं किल संकल्पश्चरतो दुश्चरं तपः श्रियतां किं न विदितः तौ अथापि निवेदितं दृष्ट्वा चरचरमिदं तपो योगो समाधिना आद्धस्ते सर्वोधिष्णेभ्यो परमिष्टि नियासनम् तदहं वर्धमानेन तपो योग समाधिना कालात्मनोश्च नित्यत्वात् तदहं वर्धमानेन तपो योग समाधिना कालात्मनोश्च नित्यत्वात् साधयिष्ये तथात्मनः अन्नथेदं विधास्ये अहम् अथापूर्वमोजसा किमन्नै कालो निर्धुतै कल्प्यान्ते वैष्णवादिभिः इति सुश्रोम निर्बन्धम् इति सुश्रोम निर्बन्धम् तपो परमास्थितः विधत्सान्तरं युक्तं स्वयं त्रिभुवनेश्वर तवासनं द्विजो गवां पारमिष्ठं जगत्पते भवायो श्रेयसे भूतै क्षेमायो विजयाय च इति विज्ञापित देवैर् भगवान् आत्मभूर्निप पोरितो भृगु दक्षाद्वैर् जजौ दैत्येश्वराश्रमं न ददर्श प्रतिच्छन्यं वाल्मीको तीन कीचकै पिपीलिकाभिराचीर्ण मेदस्त्वङ्मांसुशोणितं तपन्तं तपसा लोकानो यथाभ्रापिहितं रविं विलक्षो विस्मितः प्राहु हसंस्त्वं हंसवाहन शिवमुवाच उत्तिष्ठ उत्तिष्ठ भद्रं ते तपः सिद्धोऽसि कश्यप वरदो अहम् अनुप्राप्तो ब्रियताम् इप्सितो वरः अद्राक्षाम् अहमेतं ते हृत्स्वारं महद्भुतं दंशो भक्षितो देहस्य प्राणा हि अस्थिषु सेरते नैतात्पूर्वर्षयश्चक्रूर्न करिष्यन्ति चापरे नैतात्पूर्वोर्षयोर्षक्रूर् न करिष्यन्ति चापरि निरम्बूरधारयत् प्राणो को वै दिव्यो समाः सतं व्यवसायेन ते अनेन दुष्करेण मनस्विनां तपोनिष्ठेन भवता जितो अहं दितिनन्दन ततस्ते आशिषः सर्वा ददामि असुरपुङ्गव मर्तस्य ते हि अमर्तस्य दर्शनं न अफलं मम
से नारद वाच इति इक्तुक्त्वादि भवो इत्युक्त्वादि भवो देवो भक्षितांगं पिपिलिकोई कमंडूलो जले नोक्षत दिव्येन अमोघो राधसा स तत्किचको बल्मिका सहो ओज बलान्वितः सर्वावयव संपन्नो वज्रो संहननो जुवा उत्थितः स्तप्तो हेमाभो विभावसूरिवैधसः स निरीक्षाम्बरे देवं हंसो वाहम उपस्थितं ननाम शिरसा भूमौ तद्दर्शनो महोत्सवः उत्थायो प्राञ्जलिः प्रवोक् ईक्षणम ईक्षमानो दृशा विभुम हर्षाश्रु पुलकोद्भेदो गीरा गदगदया गृणत् गृणत् शिरन्नगशिबुवाचो कल्प्यान्ते कालो सृष्टेन जान्धेन तमसावृतम् अभिव्यानगजो गदित्वं स्वयं ज्योतिः सरोचिसा आत्मनः त्रिवृता तेदं सृजति अवति लुम्पति रजः सत्तोत्तमोऽध्याम्ने पराय महते नमः नमो आद्याय बीजाय ज्ञान विज्ञान मूर्तये प्राणेन्द्रियो मनोबुद्धि विकारोर्व्याति व्यक्तिमिहुषे नमो आद्याय बीजाय ज्ञान विज्ञान मूर्तये प्राणेन्द्रियो मनोबुद्धि विकारोर्व्याक्तिमिहुषे तमीशीषे तमीशीषे जगतस्तुश्च प्राणेन मुख्येन पतिः प्रजानं चित्तस्य चित्तेर्मनोन्द्रियाणां पतिर्महानो भूतगणाशयेषः त्वं त्वं सप्तो तन्तुनो वितनोषि त्वन्वातर्या चतुर्हत्रो को विद्या च त्वमेको आत्मा आत्मोवतानम् आदिरनन्तपारः कबीरन्तरात्मा तमेव कालो अनिमिषो जनानाम् आयुर्लवाद्यावयवै क्षीणोषि कुटस्थ आत्मा परमेष्टि अजो महांस्त्वं जीवलोकस्य च जीव आत्मा ततः परं न परम् ओपि अनेज देयस्य किञ्चिद् व्यतिरिक्तमस्ति ततः परं न परम् ओपि अनेज अनेज देयस्य किञ्चिद् व्यतिरिक्तमस्ति विद्या कलास्ति तनवश्च सर्वा हिरण्यगर्भ ओषि बृहत् त्रिपिष्ठः व्याक्तं विभो स्थूलमिदं शरीरं जैनेन्द्रियो प्राणमयो गुणांस्तम भुङ्क्षे स्थितधामानि पारमिष्टो अव्याक्तो आत्मपुरुषः पुराणः अनन्ताव्याक्तरूपेण जैनेदम् अखिलं ततं चिद् अचिच्छक्तियुक्तायो तस्मै भगवते नमः यदि दास्योऽसि अभिमतान् मे वरदोत्तम भूतेभ्यस्तु अभ्रिसृष्टभ्यो मृत्युर्मा भूत् मम प्रभु यदि दास्योऽसि अभिमतान् मे वरदोत्तम भूतेभ्यस्तु अद्विष्टेभ्यो मृत्युर्मा भूद् मम प्रभु यदि दास्योऽसि अभिमतान् वरान् मे वरदोत्तमो भूतेभ्यो स्त्वद्विसृष्टेभ्यो मृत्युर्मा भूद् मम प्रभु नान्तर्बहिर्दिवा नक्तम् अन्यस्माद् ऊभि चायुधै न भूमौ नाम्बरे मृत्युर्न नरैर्न मृगैरपि व्यासुभिर्वासु मद्भिर्वा सुरासुरो महोरगै अप्रतिद्वन्द्वतां युद्धे ऐक्योपत्वं च देहिनां सर्वेषां लोकपालानां महिमानां यथात्मनः तपोयोगो प्रभावानां जन्नरिष्यति कर्हिचित् इति श्रीमद्भागवत महापुराण परमहंस संहितायां वैयासिक्यां सप्तमस्कन्धे युधिष्ठिर नारद संवादे तृतीयोऽध्यायः समाप्तः।
अथो श्रीमद्भागवत महापुराण परमहंस संहितायां भैया शिक्षा सप्तम स्कंदे चतुर्थोध्याय प्रारंभ श्री नारद उवाच एवमृतम सतधृतिर्हिरण्यकशिपो रथो प्रदात्तपसा प्रीतो वरांस्तस्यो सुदुर्लभान से ब्रह्म उवाच ताते मे दुर्लभा पुंसां जानो वृणीषे वरान मम तथापि वितरामि अंगो वरान यद्यपि दुर्लभान ततो जगामो भगवान अमोघानुग्रहो विभुः पूजितो असुरवर्येण स्तूयमानः प्रजेश्वरैः एवं लब्धवरो दैत्यो बिभ्रद्हेममयं वपुः भगवती अकरोद्देशं भातुर्वदं मनुस्मरन् सवियेत्वो दिशः सर्वा लोकांश्च त्रीणो महासुरः देवासुरमनुष्येन्द्रो गन्धर्वो गरुडो उरगाणो सिद्धो चारण विद्याधराण ऋषीण पितृपतीन मनून रक्षो जक्ष रक्षो पिशाचेशान भू प्रेत भूतोपतीनपि सर्वसत्वपतीन जित्वा वशम आनीय विश्वजित जहार लोकपालानां स्थानानि सतेजसा दिवोद्यान श्रिया जुष्टम मध्यास्ते शत्रिविष्टपम महेन्द्र भवनम साक्षात निर्मितम विश्वकर्मणा त्रैलोक्यो लक्षायतनम मधु बाषाद बाषाखील रिद्धिमत् यत्रो विप्रमशोपाना महामरकता भुव यत्रो स्फाटिक कुड्यानि यत्रो स्फाटिक कुड्यानि वैदुर्य वैस्तंभ पंक्तयो यत्रो चित्रो वितानानि पद्मो रागासनानि च पयोहो फेन निवासया मुक्तदामो परिच्छदः कुयद्भिर्न पुरोहिर्दिव्यः शब्दयन्त इतस्ततः रत्नस्थलीषु पश्यन्ति सुदतिः सुन्दरं मुखं तस्मिन् महेन्द्रभवने महाबलो महामना निर्जितलोको एकराट् रेमे अभिबंधांग्री युग रेमे अभिबंधांग्री युग सुरादिभिः प्रतापीत्वै उर्जितश्चंड शासनः तम अंग्यो मत्यम मधुनो उरु गंधिना विवृत्तो ताम्राक्षो मशेषो धिष्णपः उपाशतो उपायनो पानी भीर बिना उपाशतो उपायनो पानी भीर बिना स्त्रीभिः स्तपो योगो बलो यसां पदं यज्ञुर्महेन्द्रासनमो यशास्थितं विश्वावशुस्तुम्बुरुरस्मदादयोः गन्धर्वसिद्धा ऋषयोस्तुवानु मुहुर्विद्वाधरंश्चाप्सरसश्च पाण्डव स एव वर्णाश्रमभिः क्रतुभिर्भुरिदक्षिणै इज्यमानो हवीर्भागानाग्रहित सेन तेजसा अकृष्टपच्चो अकृष्ट अपच्चा तशाशित शप्तो दीपवती मही तथा कामधुगा गावो नानाश्चर्यो पदम नभः रत्नाकराश्चो रत्नौघांस्तत्पत्न्यश्चोहूर्मिभिः रत्नाकराश्चो रत्नौघांस्तत् पत्नश्चोहूरुर्मिभिः क्षारुषिधु घृतोक्षो घृतोक्षौद्रो दधिक्षीरामृतोदकः शैलाद्रोणीभिराक्रीडं सर्वऋतुषु गुणान् द्रुमः दधारु लोकपालानम् एक एव पृथक् गुणान् स इत्थं निर्जितो ककुबेको वा बेकोराटो विषयान् प्रियान् स इत्थं निर्जितो ककुबेकोराटो विषयान् प्रियान् यथोपजोषं भुञ्जानो नातृपति नातृपद् अजितेन्द्रियः यथोपजोषं भुञ्जानो नातृपद् अजितेन्द्रियः एवं ऐश्वर्यमत्तस्य दीप्तस्य उच्छासनवर्तिनः कालो महान् व्यतियायो ब्रह्मशापो उपेयुषः।
तस्योग्रदंडो संविघ्नः तस्योग्रदंड संविघ्नः सर्वी लोकः स्वपालकः अन्यत्रालब्धो शरणः शरणं जजुरच्युतं तस्यै नमो अस्तु कष्टायै यत्रात्मा हरिरीश्वरः यद्गत्वा न निवर्तन्ते शान्ताः सन्यासीन अमलः इति ते संयतात्मनः समाहितो धियो अमलः उपतस्थु ऋषिकेशं विनिद्रा वायु भोजनः तेषाम् आविरभुद्वाणी अरूपा मेघो निशना सन्नादयन्ति काकुवः साधूनाम् अभयंकरी मा भैष्टो विबुधो श्रेष्ठा सर्वेषां भद्रमस्तु वः मद्दर्शनम् हि भूतानां सर्वश्रेयोपपत्तये ज्ञातोमेतस्सो दूरात्मं द्वितीयाम् अपशद्यस अपशद्यस अपशद्यत ज्ञातम् एतस्स दूरात्मं द्वितीयाम् अपशद्यत तस्यो शान्तिं करिष्यामि कालं तावत् प्रतीक्षतु यदा देवेषु वेदेषु गोषु विप्रेषु साधुषु धर्मे मयि च विद्विषः स वा आशु विनश्वति निर्वैरायो प्रशान्तायो सशुतायो महात्मने प्रह्लादायो यदा द्रुज्येत् हनिष्ययोऽपि वरोर्जितं श्रीनारदवाच इत्युक्ता लोकगुरुणा त्वं प्रणम्यो दिवकशः न वर्तन्तो गतोद्वेगा मे निरे चासुरं हतम् तस्यो दैत्योपतेः पुत्राश्चत्यारोहो परमद्भूतः प्रह्लाद अभूद् महांस्तेषां गुणैर्महदुपासकः ब्रह्मण्यः शीलसंयम सम्पन्नः सत्त्वसन्धो दिजे जितेन्द्रियः आत्मवत् सर्वभूतानाम् एको प्रियो सुहृत्तमः दासोवत् सन्नतार्याङ्घ्रि पितृवत् दीनवत्सलः भातृवत् सदृशे स्निग्धो गुरुषु ईश्वरो भावन विद्वार्थो रूप जन्माद्यो मानः स्तम्भो विवर्जितः नोद्विग्नो चित्त्यो व्यासनेषु निष्प्रियः श्रुतेषु दृष्टेषु गुणेषु अवस्तु दृक् दान्तेन्द्रियो प्राणो शरीरधीशदा प्रशान्तकामो रहिताशूर असूर जस्मिन् महोदगुणा राजन् गृह्यन्ते कोविभिर्मुहुः न ते अधुनापि धीयन्ते तथा भगवतीश्वरे जं साधुगाथा सदसि रिपवो योऽपि सुरा निपो प्रतिमानं प्रकुर्वन्ति किमुतान्ये भवादृशः गुणैरलम् असङ्ख्यैर्महात्मं तस्योऽसुच्यते वासुदेव भगवती यस्य नैसर्गिकी मतिः नस्तो कृणको बालो जडवत् तन्मनस्तया कृष्णो गृहो गृहीत्वात्मा न भेदो जगत् ईदृशम् आसीनः पर्यटन अश्नन शयान प्रपिबन ब्रुवण नानुसन्धत्तो एतानि गोविन्दो परिरम्भितः कचित् रोदति वैकुण्ठचित्या सवरश्चेतनः कचिद् हसति तच्चिन्ताह्लादोपगायति कचित् नदति कचिद् उत्कण्ठो विलज्जो नृत्यति कचित् तद्भावनायुक्तः स्तन्मयो अनुश्चकारः कचित् उत्पलकतुषीम् आस्ते संस्पर्शो निवृतः अस्पन्दो प्रणयानन्दसलिलामिलिते क्षणः स उत्तमशोकपदारविन्दयोर्निषेवया अकिञ्चनो सङ्गलब्धया त्वन्वन् परां निवृत्ति आत्मनो मुहुर्दुःसङ्गदीनस्य मनः समं वेदात् तस्मिन् महाभागवते महाभागे महात्मनि हिरण्यकशिपुराजन् अकरोद् अगमात्मजे
श्री युधिष्ठिर वाचो देवर्ष एतद् इच्छाम वेदितम तव सुव्रतो जदात्मजायो शुद्धायो पिता अदात साधवे ही अगम पुत्रानो विप्रतिकुलानो सानो पितरः पुत्रवत्सलः उपालभन्ते शिक्षार्थं नैवाघम् अपरो यथा किमुतानुवसानो किमुतानुवसानो साधुं तादृशानो गुरुदेवतानो एतत् कौतूहलं ब्रह्मण्यस्मकं विधामो प्रभु पितुः पुत्राय यद्देशो मरणाय प्रयोजितः इति श्रीमद्भागवत महापुराण प्रमथ संहितायां वैयासिक्षां सप्तमस्कन्धे युधिष्ठिर नारद संवादे चतुर्थोऽध्यायः समाप्तः। अथो श्रीमद्भागवत महापुराण प्रमथ संहितायां वैयासिक्षां सप्तमस्कन्धे पञ्चमोऽध्यायः प्रारम्भः। श्रीनारदोवाच पौरोहित्वायो भगवान् भृतः काव्यः किरासुरै षण्ड्यामर्कौ श्रुतौ तस्य दैत्यराजो गृहान्तिके तौ राज्ञा प्रापितं बालं प्रह्लादं नयकोविदं पठयामासतुः पाठान् अन्यांश्च सूरबालकान् यत्तत्र गुरुणा प्रक्तं शुश्रूवे अनुपपाठ च न साधु मनसा मेने सपराशद् गृहाश्रयम् एकदा असुरराट पुत्रम् अंकम् आरप्य पाण्डव प्रपच्छ कथ्यतां वत्स मन्नते साधु यद् भवान् श्री प्रह्लाद उवाच तत्साद् मन्य सूरवर्जदेहिनां सदा समुद्विघ्न धियामसद्गृहात् हित्वा त्वपातं गृहमन्दकूपं वनं गतो यद् हरिमाश्रयेत। श्री नारद उवाच श्रुत्वा पुत्र गिरो दैत्यः परपक्ष समाहितः जहासो बुद्धिर्बालानां भिद्यते परबुद्धिभिः सम्यग् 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 विधार्यत सम्यग् विधार्यतं बालो गुरुगृहे दियातिभिः विष्णुपक्षैः प्रतिच्छन्नैर् विष्णुपक्षैः प्रतिच्छन्नैर्न विद्यताशोधिर्यथा सम्यग् विधार्यतं बालो गुरुगृहे दियातिभिः विष्णुपक्षैः प्रतिच्छन्नैर्न विद्यताशोधिर्यथा गृहो मानीतमाहूय प्रह्लादं दैत्यजायकः प्रहस्य स्नक्ष्णया वाचा समपृच्छन्तु सामभि वत्सो प्रह्लाद भद्रं ते सत्यं कथयो मामृषा बालाना बालानति कुतःस्तुभ्याम् एषो बुद्धिविपर्ययः बुद्धिभेदः परकृतो उतो उताहो ते शत अभवत् भन्यतां शत्रुकां श्रोतुकामानं गुरुणां कुलनन्दन। प्रह्लाद उवाच परः सश्चेति असद्ग्राहो पुंसां जनमायया कृतः विमोहितो धियां दृष्टः तस्मै भगवते नमः स जदानुव्रतः पुंसां पशुभिर्विभिदति अन्न एषो तथान्न अहम् इति भेदगता अशति स एषो आत्मा स्वपरीति अबुद्धिभिर्दुरत्तयानुक्रमणो निरूपते मह्यन्ति यद्वत्मनि वेदवादिनो ब्रह्मादयो हि एष भिनत्ति मे मतिं यथा ब्रह्मत्वायु ब्रह्मन् स्वयम् आकर्षो सन्निधौ तथा मे भिद्यते चेतश्चक्रपाणेर्यदृच्छया। श्रीनादुवाच एतावद् ब्रह्मणयोक्ता एतावद् ब्रह्मणयोक्ता विरुराम महामतिः त्वं सन्निर्भत्सो कूपितः त्वं सन्निर्भत्सो भत्भर्त्सो कूपितः सुदीन राजसेवकः अनीयतम् अरे वेत्रम् अस्माकम् अजस्करः कुलाङ्गारस्य दुर्बुद्धेश्चतुर्थो अश्व उदितो
उदितोदमः तस्योदितोदमः दैत्येयो चन्दनवने जातो अयं कण्टकद्रुमः जन्मूलो उन्मूलो परशोर विष्णोर नालायितो अर्भकः इति त्वं विविधो उपावेर भीषम भीषयम स्तर्जयनादिभि प्रह्लादं ग्रहयामासो स्त्रीवर्गशोपोपादनम् ततो एनं गुरुर्ज्ञात्वा यातो ज्ञेयो चतुष्टयम् दैत्येन्द्रं दर्शयामासो मातृमिष्टो अलंकृतं पादयो पतितं बालं पतिनन्द्याशीशाशूरः प्रतिष्वज्जो परिष्वज्जो चिरं दोभ्यां परिष्वज्जो चिरं दोभ्यां परमं आपं निवृतम् आरोप्यो अंक्यम अवघ्रायो मूर्धनि अश्रु कलांबुभि असिंचन विकषाद वक्तमीदमाहो युधिष्ठिरः हिरण्यकशिपुर्वाच प्रह्लादनुच्यतां प्रह्लादनुच्यतां तातो साधीतं किञ्चिदुत्तमं कले नैतावत् आयुष्मनो यद् अशिक्षत गुरुर्भवान् श्री प्रह्लाद वाचो श्रवणं कीर्तनं विष्णोः स्मरणं पादसेवनं अर्चनं वन्दनं दास्यं सक्षमात्मोनिवेदनम् इति पुंसार्पित विष्णो भक्तिश्चेत् लवलक्षणा क्रियेत भगवती अध्यातन्मन्ये अधितमोत्तमम् निशम्मैतत् सुतो वचो हिरण्यकशिपुस्तथा निशम्मैतद् सुतो वचो हिरण्यकशिपुस्तदा गुरुपुत्रम् उवाचेदं रुषा प्रस्फुरिताधरः ब्रह्मबन्धो किम् एतत् ते विपक्षो श्रयतामसता असारं ग्राहितो बालो ममादृत्यो दुर्मते सन्ति हि साधवो लोके दूर्मैत्राच्छद्मवेशिनः तेषाम् उदेति अघं काले रोगो पातकीनमिव श्री गुरुबुद्धवाचु न मत्प्रणीतं न परो प्रणीतं सुतो वदत्ति एष तवेन्द्रशत्रो नैसर्गिकीयं मतिरस्य राजन् निजच्छमन्नुं कददास्म मान सेनादवाचो गुरुन्नैवं प्रति प्रक्तो भूयो आहा असुरसुतं नो चेत् गुरुमुखीयं ते कुतो अभद्रा सती मतिः श्री प्रह्लादवाचो मोतीर्न कृष्णे परतो शतो वा मीथो विपद्येत गृहो वृतानम् अदान्त गोभीर्विशतां तमिश्रं पुनः पुनः चर्वितो चर्वनानम् नाते विदुः सार्थगतिं हि विष्णुं दुराशयाजे बहिरार्थमानिनः अन्ध्या यथन्दैरुपनीयमानः स्तेयोऽपि शचतान्तमुरुदां निबध्या नैषां मतिस्तावदुरुक्रमाङ्घ्रिं स्पृशति अनर्थापगमो यदर्थो महीयसां पादरजो विषेकं निष्किञ्चनानं न वृणीतो यावत् इत्युक्तो परतं पुत्रं हिरण्यकशिपुरुषा अन्धीकृत्वात्मा शोत्संज्ञात् निरश्यतो महीतले अहामर्षो रुषावृष्टो कषायि भूतलोचनः बद्धतायम् अश्वयं बद्धताम् अश्वयं बद्धो निःसारतो नैरिता निःसारयतो नैरितः अयं मे भ्रातृहासो अहं हित्वा श्वानो सुहृदधोमः अयं मे भ्रातृहासो अहं हित्वा श्वानो सुहृदधोमः पितृवहन्तुः पादौ यो विष्णुर्दासवाद् अर्चति विष्णुर्वा साध्वसौ किन्नु करिष्यति असमञ्जसः सौहृदं दुस्त्यायं प्रीतोर्रहादज पञ्चायन परोऽपत्यं हितकृत् यथौषधम् परोऽपि अपत्यं हितकृत् यथौषधं स देहजो अपि अमायवत् सूत अहितः छिन्द्यात् तदङ्गं यदुतात्मनो अहितं
शेषम सुखम जीवि जीवोति यद विवर्जनात् सर्वैरुपायैर्हन्तव्यो संभोजो शयनासनै सुहृत् लिंगधरः शत्रुर् मुनेर दुष्टो मीवेन्द्रियम् नैरितास्ते समादिष्टा भर्ता वैशूलपानयः तिग्मो द्रष्टो करालश्याहास्ताम्र शुष्णु शिरोरुहा नदन्तो भैरवं नादं छिन्दि भिन्दि इति वादिनः आसीनश्चाहनं शूलै प्रह्लादं सर्वमर्मसु परे ब्रह्मणि अनिर्देशे अनिर्देशे भगवति अखिलात्मनि युक्तात्मनि अफला आसन अपुण्यस्य एव सत्क्रियाः प्रयासे अपहते तस्मिन् दैत्येन्द्रः परिशंकितः चकार तद्वधोपायानो निर्बन्धेन युधिष्ठिर दिग्गजैर्दन्दशूकेन्द्रैरभिचारावापातनै मयाभिः सन्निरोधैश्च गरोदानैरभोजनै हीमो वैयाग्निसलिलै पर्वताक्रमणैरपि न शशाको यदा हन्तुम् अपापम् असुरः सुतम् चिन्त्यां दीर्घतमां प्राप्तस्तत्कर्तुम् अभ्युपद्यत एष मे बहवा साधुक्तो वधोपायश्च निर्मितः तैस्त्वैर्द्रोहैर्रसद् असद्धर्मैर्मुक्तो सेनैव तेजसा एष मे बहव साधुक्तो वधोपायश्च निर्मितः तैस्त्वैर्द्रोहैरसद्धर्मैर्युक्तो सेनैव तेजसा वर्तमानो अभिदुरे वै बालोऽपि अजराधीरयं न विस्मरति मे अनाज्यं सुनसेव इव प्रभु अप्रमेयानुभावो अयम् अकुतश्चित् भयमरः अप्रमेयानुभावो अयम् अकुतश्चित् भयो अमरः नूनम् एतद् विरोधेन मृत्युर्मे भविता न वा इति तच्चिन्तया किञ्चित् म्लानश्रियो मधोमुखं संज्ञामर्कौ वौशनोऽसौ विविक्त इति होचतु जीतं तयैकेन जगत्त्रयं भ्रुवोर्विजृम्भणस्तत्रो समस्तोऽधिष्णपं न तस्य चिन्त्यां तव नाथो चक्ष्महे न वै शिशूनां गुणोदोषयोः पदम् इमं तु पाशैर्वर्णश्रवध्या निधेहि भीतो न पालयते यथा बुद्धिश्च पुंसो वयसार्जसेवया यावद् गुरुर्भार्गवो आगमिष्यति तथेति गुरुपुत्रोक्तो मनोज्ञायेदम् अभिवृत् धर्मो हि अस्सो उपोदिष्टव्यो राज्ञां जो गृहो मेधिनां धर्मम् अर्थञ्च कामञ्च नितराञ्चानुपूर्वशः प्रह्लादाय उचतु राजन् प्रश्रयावनात् अवनताय च यथा त्रिवर्गं गुरुभिरात्मने उपशिक्षितं न साधु मेने तच्छिक्षां दन्दाराम उपवर्णितां जदाचार्यः परावृत्तो गृहो मेधिरकर्मसु वयस्यैर्बालकैस्तत्र सोपहूतो कृतक्षणै अथो तान् सक्ष्णया वाचा प्रत्याहूयो महाबुधो उवाच विद्यांस्तन्निष्ठां कृपया प्रहसन्निव ते तु तद्गौरवात् सर्वे त्यक्तो क्रियापरिच्छदा बाला अदिशितो धियो दन्दरामेरीते हितोयि पर्युपासतो राजेन्द्रो तन्यस्तु हृदयक्षणः तान् आहो करुणो मैत्रो महाभागवतो असुरः इति श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्यां सप्तमे स्कन्धे प्रह्लादनुचरिते पञ्चमोऽध्यायः समाप्तः अथो श्रीमद्भागवते महापुराणे परमहंससंहितायां वैयासिक्यां सप्तमे स्कन्धे षष्ठोऽध्यायः प्रारम्भः श्री प्रह्लादवाच
कौमार आचरित प्राज्ञ धर्मान भगवता निहो दुर्लभम मानुषम जन्म तदपि अध्रुव अध्रुवम अर्थदम यथा हि पुरुष सेह विष्णु पादोपसर्पणम जदेश सर्वभूतानां प्रियो आत्मेश्वरः सुहृत् सुखम ऐन्द्रियकं दैत्या देहयोगेन देहिनां सर्वत्र लभते दैवाद् यथा दुःखम् अजत्नतः तत्प्रयास न कर्तव्यो यतो आयुर्व्ययोः परं न तथा विन्दति क्षेमं मुकुन्दचरणाम्बुजं ततो यतेत कुशलः क्षेमायो भवमाश्रितः शरीरं पुरुषं यावन्न विपद्येत पुष्कलम् पुंसो वर्षो शतम हि आयु तदर्थो चाजितेन अजितात्मनः पुंसो वर्ष शतम हि आयु अर्धं चाजितात्मनः निष्फलं यद् असौ रात्रं शेते अंधं प्रपितस्तमः मुग्धस्य बाल्ये कैशरे क्रीडतो याति विंशति जरयाग्रस्तदेहस्य याति अकल्पस्य विंशति दुरापुरेण कामेन महेन च बलीयसा शेषं गृहेषु शक्तस्य प्रमत्तस्वापयातिः को गृहेषु पुमान शक्तमात्मनम् अजितेन्द्रियः स्नेहपाशैर्दिढैर्बद्ध उत्सहेत विमोचितुम् कोनु अर्थो तृष्णां विसृज्येत प्राणेभ्योऽपि य ईप्सितः जं किरानति अशुभिः जं किरण्य जत् जं वचन कोनु अर्थो तृषां विसृज्येत प्राणेभ्योऽपि य ईप्सितः जं क्रीणाति अशुभिः पृष्ठैस्तत् पेष्टैस्तस्करो सेवको वनिको कोनु अर्थो तृष्णां विसृज्येत प्राणेभ्योऽपि य ईप्सितः जं क्रीणाति अशुभिः पेष्टैस्तस्करो सेवको वनिको कथं प्रियाया अनुकम्पिताया संज्ञं रहस्यं रुचिरांश्च मन्त्रान् सुहृत्सु तत्स्नेहसितः शिशूनां कलाक्षराणाम् अनुरक्तचित्तः पुत्रानुस्मरंस्ता दुहितृहृदया भ्रातॄन स्वस्तिर्वा पितरौ च दीनौ पुत्रानुस्मरंस्ता दुहितृहृदया हृदया भ्रातॄन स्वस्तिर्वा पितरौ च दीनौ पुत्रानुस्मरंस्ता दुहितृहृदया भ्रातॄन स्वस्तिर्वा पितरौ च दीनौ गृहाणो मनोज्ञो उरुपरिच्छदांश्च वृत्तिश्च कुल्यः पशुभित्ववर्गान् त्यजेतो कोशस्कृद् इवेहमानः कर्माणि लोभाद् अभिदीप्तकामः औपस्थो जिह्वं बहुमन्यमानः कथं विराज्येत दुरन्तमोह कुटुम्बपोषायो वियत् निजायोर्न बुद्धते अर्थं विहतं प्रमत्तः सर्वत्र तापत्रय दुःखितात्मा निर्विद्यते न स कुटुम्ब रामः वृत्तेषु नीत्वाभिनिविष्टचेता विद्वांश्च दोषं परिवित्तहर्तुः प्रत्येहो वा अथापि अजितेन्द्रियः तदान्तकामो हरते कुटुम्बी विद्वानपि त्वं दनुया कुटुम्बं पुष्णन स लोकाय न कल्पते वै यः स्वीयो परोक्षो विभिन्नो भावस्तमो प्रपद्येत यथा विमूढः यतो न कश्चित् क्वच कुत्रश्चिद् वा दीनः स्वमात्मनम् अमलं समर्थ विमोचितुं कामदृशां विहारो क्रीडामिगो सन्निगडो निसर्ग विसर्गः ततो विदूरात् परिहित्व दैत्येषु सङ्गं विषयात्मकेषु उपेत नारायणम् आदिदेवं स्वमुक्तसङ्गै ऋषितो अपवर्गः न हि अच्युतं प्रणयतो बहवायासोऽसुरात्मजः आत्मोत्वात् सर्वभूतानां सिद्धित्वात्
इहो सर्वतः परावरेश भूतेषु ब्रह्मांतस्तावरादिषु भौतिकेषु विकारेषु भूतेषु अथ महत्सु च गुणेषु गुणसाम्ये च गुणव्यातिकरे तथा एक एव परो हि आत्मा भगवान ईश्वरो अव्ययः प्रत्योग आत्मस्वरूपेण दृश्यरूपेण च स्वयं व्यापो व्यापको निर्देशो हि अनिर्देशो अविकल्पितः केवलानुभवानंद स्वरूपो परमेश्वरः माययान्तरहितैश्वर्यो इयते गुणसर्गया तस्मात् सर्वेषु भूतेषु दयां कुरुतो सौहृदम् भावमाशुरो मुन्मुच्य जया तुष्पति अधक्षयः तुष्टे च तत्र किमलभ्यम् अनन्त आद्ये किं त्वैर्गुणो गुण व्यतिकरादिहो जे शसिद्धा तुष्टे च तत्र किमलभ्यम् अनन्त आद्ये किं त्वैर्गुण व्यतिकरादिहो जे शसिद्धा धर्मादयोः किम् अगुणेन च काङ्क्षितेन सारं जुषां चरणयोरुपगायताम् न धर्मार्थकाम इति जो अभिहितो स्त्रीवर्ग इच्छास्त्रयी नयोदमौ विविधा च वार्ता मन्ये तदेतदखिलं निगमस्य सत्यं स्वात्मार्पणं स्वसुहृदः परमस्य पुंस ज्ञानं तदेतदमलं दुर्वापमाहो नारायणो नरसखः किलो नारदायो एकान्तीनां भगवतस्तदकिञ्चनानां पदारविन्दरजसापृतो देहिनां सत् श्रुतो मेताद् मया पूर्वं ज्ञानं विज्ञानसंयुतं धर्मं भागवतं शुद्ध्यं नारदाद्देवदर्शनात् श्रीद्वैतपुत्रा प्रह्लाद त्वं वयं चापि नार्तेरन्यं विद्महे गुरुं श्रीप्रह्ला श्रीद्वैतपुत्रा उचु प्रह्लाद त्वं वयं चापि नार्तेरन्यं विद्महे गुरुम् एताभ्यां गुरुपुत्राभ्यां बालानं ओपीहि ईश्वरो बलशान्तः पुरस्तस्य महत्सङ्गो दुरन्वयोः छिन्धि नः संशयं सोम साक्षेत् विश्रम्भकारणम् इति श्रीमद्भागवत महाप्रभुसंहितायां वैयासिक्यां सप्तमस्कन्धे प्रह्लादानुचरिते षष्ठोऽध्यायः समाप्तः अथो श्रीमद्भागवत महाप्रभुसंहितायां वैयासिक्यां परमहंसभागवतीतायां वैयासिक्यां सप्तम स्कन्धे प्रह्लादनुचरितं षष्ठोऽध्यायः समाप्तः अथो श्रीमद्भागवती महापुराण परमहंसभागवतीतायां वैयासिक्यां सप्तम स्कन्धे सप्तमोऽध्यायः प्रारम्भः श्रीनारदाय उवाच नारद उवाच श्रीनारद उवाच एवं दैत्यसुतैः पृष्ठो महाभागवतो शूर उवाचो स्मयमानस्थान स्मरन् मदनुभाषितं श्रीप्रह्लादवाचो पितरी प्रस्थिते अस्माकं तपसे मन्दराचलं युद्धोद्यमं परं चक्रुर्विबुधा दानवान् प्रति पिपीलिकैरहीरिव दृष्टा लोको उपतापनः पापेन पापो भक्षीति वदन्तो वसवादयोः तेषामतिबलोद्योगं तेषामोतिबलोद्योगं निशम्यासुरजुतपः बद्धमानः सुरैर्भीता दुद्रुवो सर्वतो दिशं कलत्रो पुत्रो विप्ताप्तानो गृहाणो पशुपरिच्छदान् नावीक्षमाणः स्त्वरितः सर्वे प्राणो परिप्सवः बलुम्पन् राजोऽसीवीरम् अमराजयकाङ्क्षिणः इन्द्रस्तु राजमहिषिं मातरं मम चाग्रहीत् नियमानं भयोद्विग्नान् रुदन्ति कुरुरीमिव जदृच्छयागतस्तत्रो देवर्षि ददृशे पथि प्राहो नैनं सुरपते नेतुम् अर्हसि अनागसं मुञ्च मुञ्च महाभागसतीं परपरिग्रहं सीन्द्रुवाच आस्ते अस्या जठरे वीर्यम् अभिषज्यं सुरद्दिशः आश्यतां यावत् प्रसवं मोक्षे अर्थपदवीं गतः श्रीनारदवाचो अयं निष्किल्विषः साक्षात् महाभागवतो महान्
तया न प्राप्स्यति संस्थानम् अनंतानुचरो बलि इति उक्तास्त्वां विहाय इन्द्रो देवर्षेर्मानयनो वचः अनंत प्रिय भक्तैनां परिक्रम दिवं यजौ ततो मे मातर ऋषि समानय निजश्रमे आशास्य हस्यतां वत्से यावत् ते भर्तुरागमः तथेति अवत्सित देववर्षे देववर्षेर अंतके साकुतो भय जावद्वैतो पतिर घोरात तपसो न निवर्ततो ऋषिं पर्यचरत तत्रो भक्त्या परमया सति अन्तर्वत्वी स्वगर्वस्य खेमा इच्छा प्रसूतये ऋषिः कारुणिकस्तस्या प्रदाद उभयमीश्वरः धर्मस्य तत्त्वं ज्ञानञ्च माम् ओपि उद्दिश्य निर्मलं तत्तु कालस्य दीर्घत्वात् स्त्रीत्वात् मातुः स्थिरो दधे ऋषीणानुगृहीत्वं मां नाधुनापि यहात्सतिः भवतामपि भूयात् मे यदि श्रद्दधते वचः वैशारदिधि श्रद्धातः स्त्रीबालानञ्च मे यथा जन्माद्याः षडी मे भावा दृष्टा देहस्य नात्मनः फलानामिवो वृक्षस्य कालेनेश्वरमूर्तिना आत्मा नित्य अव्ययोः शुद्ध एकः क्षेत्रज्ञ आश्रयोः अविक्रियः सदृग् हेतुर्व्यापको असंज्ञानावृतः असंज्ञानावृतः एतैर्द्वादशोभिर्विद्यानात्मनो लक्षणैः परै अहम् ममेति असद्भावं देहादौ मोहजं त्यजेत् शरणं यथा ग्रावसु हेमकारः क्षेत्रोषु योगैस्तत् अभिज्ञः आप्नुयात् क्षेत्रेषु देहेषु तथात्मो योगी योगैराध्यात्मोऽपीत् ब्रह्मगतिं लभेत अष्टौ प्रकृतयोः प्रोक्तास्त्रयो एव हि तद्गुणः विकारः सरसाश्चर्यैः पुमानेकः समन्वयात् देहस्तु सर्वसंज्ञातो जगत्तस्तुरिति द्विधा अत्रैव मृगो पुरुषो नेति नेतीति अत त्यजन् अन्ययव्यतिरेकेण विवेकेन उषतात्मना सर्गस्थानसमाम्नायैर्विमिश्राद्भिरसत्तरैः बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति वृत्तयो ता जेनैवानुभूयन्ते शोधक्षः पुरुषः परः त्रिभिः एभिः स्त्रीवर्णैः पर्यस्त्वैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूप आत्मनो बुद्धेद्गन्धैर्वायुमिवान्वयात् एभिः स्त्रीवर्णैः पर्यस्त्वैर्बुद्धिभेदैः क्रियोद्भवैः स्वरूपमात्मनो बुद्धेद्गन्धैर्वायुमिवान्वयात् एतद्दारो हि संसारो गुणकर्म निबन्धन अज्ञानमूलो अपार्थो ओपि पुंसः स्वप्नो इवार्पते तस्माद् भवद्भिः कर्तव्यं कर्मानां त्रिगुणात्मनं बीजो निर्हरणं योगः प्रवाहो उपरम धियः तत्रोपायो सहस्रानामयं भगवतोदितः जदीश्वरी भगवती यथा जयिरञ्जसारतिः गुरुशुश्रूषया भक्त्या
सर्वो लाभार्पणेन च संगेन साधु भक्त्यानां ईश्वराराधनेन च श्रद्धया तत्कथायांच कीर्तनैर्गुणकर्मणां तत्पादाम्बुरुहोध्यानात् तल्लिङ्गेक्षारोहणादिभिः हरिः सर्वेषु भूतेषु भगवानस्त ईश्वरः इति भूतानि मनसा कामैस्त्वयि साधु मानयत् एवं निर्जितो सर्ववर्गैः क्रियते भक्तिरीश्वरे वासुदेव भगवते यया संलभते रतिः निशम्य कर्माणि गुणान् अतुल्यानो विरजानि लीलातनुभिकृतानि जदाति हर्षोत्पुलकाश्रु गद्गदं प्रोत्कण्ठो उद्गायति रौति नित्वति यदा गृहग्रस्त इव क्वचिद् हसत्याक्रन्दते धायति वन्दते जनं मुहुशशनो भक्ति हरे जगत्पते नारायणे त्वात्मो मतिर्गतोत्रपः तदा पुमानो मुक्त समस्त बन्धनस्तद्भावो भावानुकृताशयाकृतिः निर्दग्धो बीजानुशयो महीयसा भक्ति प्रयोगेन समेत्वाधक्षजम् अधक्षजालम्भो मिहाशुभात्मनः शरीरिणः संसृतिश्चक्रो सातनम् तद्ब्रह्म निर्वाणसुखं विदुर्बुधास्ततो भजध्वं हृदये हृदीश्वरम् कोऽति प्रयासो शूरबालका हरेरुपाससे स्वे हृदि छिद्रवत्सतः शस्यात्मनः चक्षुरवि चक्षुरशेषदेहिनां समाम्नतः किं विषयो उपपादनै रायः कलत्र पशवः सुतादयो गृहामही कुञ्जरो कोशो भूतयोः सर्वे अर्थकामः क्षणो भङ्गुरायुषः कुर्वन्तिमर्थस्य कियत् प्रियं चला एवं हि लोकः क्रतुभिः कृता अमि क्षैष्णवः शातिशया न निर्मलः तस्माद् अदृष्टश्रुतदूषणं परं भक्तोक्त ईशं भजतात्मलब्धये जदर्थ इहो कर्माणि विद्वन्मानोस् सकृत् नरः करोति अतो विपर्यासम् अमोघं विन्दति फलम् सुखाय दुःखो मोक्षाय संकल्प इहो कर्मिणः सदाप्नोति हया दुःखो मनीहायः सुखावृतः सुखाय दुःखमोक्षाय संकल्प इहो कर्मिणः सदाप्नोति हया दुःखो मनीहायः सुखावृतः कामानुकामयति कामैर्यदर्थमिह पुरुषः स वै देहस्तु पारक्यो भङ्गुरो जाति उपैति च किमु व्यावहृतात्पत्यादारोगारो धनादयो राज्यकोशो गजामत्तो भृत्वाप्ता ममतास्पदः किम् एतैरात्मनः स्तुच्छैः सह देहेन न स्वरै अनर्थैरर्थो सञ्चासैर्नित्यानन्दो रसो दधे निरुपतामिहो स्वार्थः कियान् देहो भृते असुरः निषेकादिषु अवस्थासु क्लिश्यमानस्य कर्मभिः कर्माण्य आरभते देही देहेनात्मनुवर्तिना कर्मभिः स्तनुते देहम् उभयं तु अविवेकतः तस्मादर्थाश्च कामश्च धर्माश्च जदपाश्रयः भजता निहात्मनाम् अहि मही नहिहं हरिमीश्वरम् तस्माद् अर्थाश्च कामाश्च धर्माश्च जदपाश्रयः
भजतानीहात्मनाम मनीहम हरिमेश्वरम सर्वेषामोपि भूतानाम हरिरात्मेश्वरः प्रियः भूतैर्महद्भिः स्वकृतैः कृतानाम जीवो संगितः देवो असुरो मनुष्यो वा यक्षो गंधर्व एव वा भजन मुकुंद चरणं स्वस्तिमानो सात यथा वयम् नालं दियत्वं देवत्वं ऋषित्वं वासुरात्मजः प्रिणनायो मुकुंदस्य न वृत्वं न बहुज्ञता न दानो तपो नेज्या न शौचं न व्रतानि च प्रियते अमलया भक्त्या हरि अन्नत विरम्बरम् ततो हरौ भगवती भक्तिं कुर्वतो दानवः आत्मोपमेन सर्वत्रो सर्वभूतात्म ईश्वरे ततो हरो भगवती भक्तिं कुरुतो दानवः आत्मोपमेन सर्वत्रो सर्वभूतात्मो मीश्वरे दैत्यया यक्षो रक्षांसि स्त्रियः शूद्रा व्रजौकसः खगा मृगः पापो जीवः सन्ति हि अच्युततां गतः एतावानेव लोके अस्मिन् पुंसः स्वार्थो परः श्रितः एकांत भक्तिर्गोविन्दे यत् सर्वत्रो यदीक्षणम् इति श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्षां सप्तम स्कन्दे बलानुशासनं नाम सप्तम अध्यायः समाप्तः अथो श्रीमद्भागवत महापुराणे परमहंस संहितायां वैयासिक्षां सप्तम स्कन्दे अष्टम अध्यायः प्रारम्भः श्री नारद उवाच अथो दैत्यो सुतः सर्वे श्रुत्वा तदनुवर्णितं जगृहोर्निरवध्यात्मन्नैव गुरवोऽनुशिक्षितम् अथाचार्यो श्रुतस्तेषां बुद्धिमेकान्त संस्थितां आलक्ष्यो भीतः स्तरितो राज्ञो आवेदयज्यथा कूपावेशो चलद्गात्रः पुत्रं हन्तुं मनो दधि क्षिप्ता परुषया वाचा प्रह्लादं मतदर्हणम् अहे क्षमानः पापेन तिरश्चिरेण चक्षुषा प्रस्रयावनतं दान्तं बध्याञ्जलिमवस्थितं सर्पो पदाहत इव शशनो प्रकृतिदारुणः श्रीहिरण्यकशिपुर्वाच हे दुर्विनीतो मदात्मनो कुलभेदकराधमः स्तब्धं मच्छासनोद्वृत्तं निश्ये त्वाद्यो जमक्षयं क्रुद्धस्य जस्यो कम्पति त्रयो लोकः स्वयेश्वरः तस्यो मे अभितवद् मूढशासनं किं बलो अत्तगा श्रीप्रह्लादो उवाच न केवलं मे भवतश्च राजन् स वै बलं बलीनाञ्च परेषां परे अवरे अमि स्थिरजङ्गमाजे ब्रह्मादयो येन वशं प्रणीतः स ईश्वरो कालो उरुक्रमो असौ वजः स्वहो सत्त्वो बलेन्द्रियात्मा स एव विश्वं परमः स्वशक्तिभिः सृजति अवति अति गुणोत्रयेशः जहि असूरं भावमिमं स्वात्मनम् आत्मनः जहि असूरं भावमिमं तमात्मनः समं मनो धत्सो न सन्ति विद्विषः रीते अजिताद् आत्मन उत्पथे स्थितात् तद्हि अनन्त तद्हि झनन्तस्यो महत् सम अर्हणं दस्यून पुरा सन्न विजित्तो लुम्पतो मन्यन्तो एके स्वाजित्वा दिशदशो जीतात्मनो यज्ञस्य समस्यो देहिनां साधो समो अप्रभाकुतो परे हिरण्यकशिपुवाचो व्यक्त्यं तं मर्तुकाम असि हिरण्यकशिपुवाचो व्यक्त्यं तं मर्तुकाम असि जो अति मात्रं विकत्सेसि
मुमूर्षानम मुमूर्षानम ही मंद्यात्मनो नोनु शूर विक्लवा गिरहा जस्तया मंदधी भाग्योक्तो जस्तया मंद भाग्योक्तो मदन्यो जगदीश्वरः काशो जदीशा सर्वत्र कस्मात् स्तंभेन दृश्यति सो अहम विकत्तमानस्य शिरः कयाद हरामिति गोपायेथ हरिस्त्वाद्यो जस्तेश शरणम शरणमीप्सितम् एवं दुरुक्तोर् मुहुरर्दयनो रुषा सुतम् महाभागवतम् महाशुरः खर्गम् प्रगृज्योत्पतितो खर्गम् प्रगृज्योत्पतितो वरासनात् स्तंभम् तताराति बलः समुष्ठिना तदैव तस्मिन् निनदो अति भीषणो बभूव जेनांडो कटावमस्फुटत् जंगवै सधिष्णोपगतम् त्वायादयो श्रुत्या सधामात्तयमंगमेन्द्रे सविक्रमणो पुत्रो बधेप्सुरोजसा निशम्यो निरहादम् अपूर्वम् अद्भुतम् अन्तः सभायं न ददर्श तत्पदम् वितत्रो शूरजेनो सुरारियूथपः सत्यं विधातुं निजभित्वभाषितं व्यापिञ्च भूतेषु अखिलेषु च आत्मनः अदृश्यत्वात्वाद्भूतरूपमुद्वहन स्तम्भे सभायं न मिगो न मानुषं सशक्तोमेण परितो विपस्वनो स्तम्भस्य मध्यात् अनु निर्जीहानम् नायम नायम मृगो नापि नरो विचित्रमह किम एतत् निमिगेन्द्ररूपम् मीमांसमानस्य समुत्थित ग्रते नृसिंहरूपस्तदलं भयानकम् प्रतप्तचामि करचण्डलोचनं स्फुरत् जटाकेशोरजिमृताननं करारदंष्टं करवालचञ्चलखुरान्तजिह्वं भ्रुकुटीमुखोल्बणं स्तब्धोर्धोकर्णं गिरिकन्दराद्भूतव्यत्याश्यनाशं हनुभेदभीषणं दिवि स्पृशत्कायो मदीर्घ पीवर ग्रीवोरुवक्षस्थलम् अल्पमध्यसम् अल्पमध्यमं चंद्रांशु गौरैश्छुरितं तनुरुहैर्विशग विशग भुजानेकशतं नखायुधं दुरासदं सर्वनिजो दुरासदं सर्वनिजेतो आयुधं दुरासदं सर्वनिजेतो रायुधो प्रवेक विद्रावित दैत्यदानवं प्रायेण प्रायेण मे अयं प्रायेण मे अयं प्रायेण मे प्रायेण मे अयं हरिण उरुमायिना प्रायेण प्राणि प्रायेण अयं हरिण उरुमायिना वदः श्रीत अनेन समोद्दतेन किम् एवं ब्रवंस्तुभ्यो अपतत् गदायुधो नदन नृसिंहं पति दैत्यकुञ्जरः अलक्षित अग्नौ पतितः पतंग्यमो अलक्षित अग्नौ पतितः पतंग्यमो यथा नृसिंहौ यसि ससूरस्तदा न तद्विचित्रं खलु सत्त्वधाम्नि न तद्विचित्रं खलु सत्त्वधाम्नि सतेजसा जो अनु पुरा अपि वत्तमः ततो अभिपद्यो अभोहनत् महासूर रुषा नृसिंहं गदयो उरुबेगया त्वं विक्रमन्तं सगदं गदाधरो महोरगं स्तार्खसूतो यथाग्रहित सतस्यो हस्तोत्कलितहस्तदाशूरो विकृतो जद्बहिर्गुरुदात्मतः असाधु अमन्यन्तो हृतौ कशो अमरा घनच्छदा भारतो सर्वधिष्णपः त्वं मन्नमानो निजवीर्यसंकितं तद्हस्तमुक्तो निहरीं महासुरः पुनः स्तं मासज्जतो खड्गचर्मणि प्रगृज्य वेगेन गतश्रमो मृधे त्वं सेन वेगं शतचन्द्रवत्मभिश्चरन्तं चरन्तं अच्छिद्रम् उपरि अधो हरिः कृत्वाट्टहासं खरम् उत्सनोल्वनं निमीलिताक्षं जगृहे महाजवः विश्वक् स्फुरन्तं ग्रहणातुरं हरिर्व्यालो यथाक्षुं कुलीशक्
खतस्तचम दारी उरु मापत्तो ददार लीलया नखैर जथाहिम गरुरो महाविषम संग्रम्भो संग्रम्भ दुष्प्रेक्षो करालोचन व्यत्याननान्तं बिलिहनं स युहया अश्रिग्लोवाक्तारुणो केशर ननो यथान्त्रमाली दीपहत्तया हरिः नखाङ्कूरोत्पाटितो हृत्सरोरुहं विसृज्य तस्यानुचरानुदायुधान अहनं समन्त्याद् नखो शस्त्रपाणिभिर्दोर्दण्डजूथो अनूपोत्थानो सहस्रशः शटावधूता जलदहा परापतनो गृहाश्च तद्दृष्टिभ्रमिष्टोरोचिसः अम्भोधयोः सासो हता विचिक्षुभूर्निरहादभीता दिगीभा विचिक्रुषु दोस्तत्षटोत्क्षिप्ताभिमानसङ्कुला पुरोत्सर्पतोक्षा च पदाभिपीडिता शैलः समुत्पेतुरमुस्सरंहसा तत्तेयसाक्षं ककुभो न रेजिरे ततः सभायाम् उपोविष्टम् उत्तमे नृपासने संवृतोत्तेयसं विभुम् अलक्षितोद्वैरथम् अत्यमर्षं प्रचण्डवक्त्वं न बभाजो कश्चन निशम्य लोकत्रयम् अन्तकज्वरं तमादिदैत्यं हरिणा हतं हृदे प्रहर्ष वेगोत्कलिताननामुहुः प्रसूनवर्षैर्बभ्रिषु सुरस्त्रियः तदा विमानाबलिभिर्नवस्वलं दिदीक्षतां साङ्कूलमासो नाकिनां सुरानकादुन्दुभयोऽथो जघ्नीणे गन्धर्वमुक्षान्नन्नीतूर्जज्ञुः श्रियः तत्रोपव्रजो विबुधा ब्रह्मेन्दो गिरिशादयोः ऋषयोः पितरः सिद्ध्या विद्वाद्धरो महो रोगः मनवः प्रजानं पतयो गन्धर्वाप्सरोश्चारणः यक्षः किङ्पुरुषास्तातु वेतालः सहो किन्नरः ते विष्णुपर्षदः सर्वे सुनन्दो कुमुदादयोः मूर्धीव ध्याञ्जलिपुटा आसीनं तीव्रे तीव्रतेजसं इडीडे नरसार्दुलं नाति दूरचरः पृथक् श्रीब्रह्मवाचो नतोऽस्मि अनन्ताय दुरन्तशक्तये विचित्तवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिसंयमानो गुणैः सलीलया सन्दधति अव्ययात्मनि श्रीरुद्रवाचो कूपो कालो युगान्तस्ते हतो अयम् असुरोऽल्पकः तत्सूतं पाहि उपसृतं भक्त्यं ते भक्तवत्सल श्री इन्द्र उवाच प्रत्यानीतः परमो भवता त्रायता न सभागा दैत्याक्रान्तं हृदयकमलं तद्गृहं प्रत्योबोधि कालग्रस्तं कियद् ईदम् अहो नाथो शुश्रूषतां ते मुक्तिस्तेषां नहि बहुमता नारसिंहापरै किम् श्रीरिषयौचु त्वं नस्तपः परमं माथो यदात्मतेज जेनेदम् आदिपुरुषात्मगतं सर्कथ तद्विप्रलुप्तम् अमुन अद्यो शरण्यपालो रक्षागृहीतवपुषा पुनोरन्यमंस्था श्रीपितरौचु श्राद्धानि जो अधि बुभुजे श्रीपितरौचु श्राद्धानि नो अधि बुभुजे प्रसवं तनूजैर्दत्यानि तीर्थसमये ओप्यपिबत् तिलाम्बु जशोदराद् नखो विदीर्णवो पादो ज आच्छत्तस्मै नमो निहरये अखिलधर्मगोपत्रे
श्री सिद्धा उचु जो नो गतिम जोगो सिद्ध्याम असाधु रहार्षिद योगो तपो बलेन नाना दर्पम त्वं नखैर विददार तस्मै तुभ्यां प्रणतः स्मो निशिंघ श्री विद्याधराउचु विद्यां पृथग धारणया अनुराध्यां विद्यां पृथग धारणया अनुराध्यां नशेद अज्ञ बलो वीर्यदीप्त सजेन संख्ये पशुबद्धस्त्वं माया नृसिंहं प्रणतः स्म नित्यं श्री नागाउचु जेन पपेन रत्नानि स्त्रीरत्नानि हतानि न यद्वक्षो पाटनेनासं दत्यानन्दो नमस्तुते श्रीमनवौचु मनवो वयं तव निर्देशकारिणो दितिजेन देव परीभूत शेतव भवता क्षलः स उपसंहृतः प्रभो करवामते किम् अनुधायी किङ्करान् प्रजापतयोचु प्रजेशा वयं ते परेशाभिसृष्टा न जेन प्रोजा वै सृजामो निषिद्धः स एष त्वया भिन्नो वक्षा नु शेते जगदमंगलम सत्वमूर्तेर अवतारः श्री गंधर्वाउचु वयम विभूति नटो नट्टो गायका जेनात्मो साद वीर्यो बलो यशा कृतः स ईशो नीतो भवता दशामीमां किमुत्पथस्त कुशलाय कल्पते श्री चारणाउचु हरे तवांघ्रिपंकजं भवा बवर्गमाश्रितः जदीश साधु हृच्छयास्तया सूरो समापितः श्रीचरणौचु हरिस्तवाङ्घ्रिपङ्कजं भवापवर्गमाश्रितः जदीशो साधु हृच्छयोस्तया सूरः समापितः श्रीजक्षाउचु वयम् अनुचरमुक्षः कर्मभिस्ते मनोज्ञैस्त इहो दीति सूतेन प्रापिता बाहकम् स तु जनो परितापं तत्कृतं जानता ते नरो हरोपनीतः पञ्चतां पञ्चविंशं श्री किं पुरुषावचु वयं किं पुरुषास्तु अन्तु महापुरुष ईश्वरः अयं कुपुरुषो नष्टा धिक्कृतः साधुभिर्जदा श्री वैतालिक उचु सभासु शत्रीषु तवामलं जसो गीत्वा सपर्यां महति लभामहे यस्तामनीषीद् वशोमेष जस्तामनीषीद् वशमेष दुर्जनो दृष्टा हतस्ति भगवान् यथामयः श्री किन्नराचु वयमीशो किन्नरो गणः स्तवानुगा दितिजेन बिष्टिम अमूना अनुकारितः भवता हरे स ब्रिजीतो असौ आदितो नरसिंहनाथो विभवायनो भव श्री विष्णुपार्षदाउचु अद्वैताद् हरि नरो रूपमद्भुतं ते दृष्टं न शरणदो सर्वलोको शर्म सो अयं ते विधिकरो ईशो विप्रसप्तः तस्येदं निधनम् अनुगृहाय विद्मः इति श्रीमद्भागवत महाप्रभु परमहंस संहितायां वैयासिक्षां सप्तमो स्कन्धे हिरण्यकशिपुवधो अष्टमोऽध्यायः समाप्तः।